ओम श्री गुरुभ्यो नमः। हरिः ओम। ॐ श्रीगुरुभ्यो नमः। हरिः ओम्। प्रजापतिरश्वमेधमसृजत। प्रजापतिरश्वमेधमसृजत, प्रजापतिरश्वमेधमसृजत। सोऽस्मात् सृष्टो वा आक्रामत्। सोऽस्मात् सृष्टो वा आक्रामत्, सोऽस्मात् सृष्टो वा आक्रामत्। तमष्टादशिभिरनुप्रायुङ्क्ता। तमष्टादशिभिरनुप्रायुङ्क्ता, तमष्टादशिभिरनुप्रायुङ्क्ता। तमाप्नोत्। तमाप्नोत्, तमाप्नोत्। तमाप्त्वाष्टादशिभिरवारुन्धा। तमाप्त्वाष्टादशभिरवारुन्धा, तमाप्त्वाष्टादशभिरवारुन्धा। यदष्टादशिना लभ्यन्ते। यदष्टादशिना लभ्यन्ते, यदष्टादशिना लभ्यन्ते। यज्ञमेव तैराप्त्वा यजमानो वरुन्धे। यज्ञमेव तैराप्त्वा यजमानो वरुन्धे, यज्ञमेव तैराप्त्वा यजमानो वरुन्धे। संवत्सरस्य वा एषा प्रतिमा। संवत्सरस्य वा एषा प्रतिमा, संवत्सरस्य वा एषा प्रतिमा। यदष्टादशिनः। यदष्टादशिनः, यदष्टादशिनः। द्वादशमासाः पञ्चर्तवः। द्वादशमासाः पञ्चर्तवः, द्वादशमासाः पञ्चर्तवः। संवत्सरोऽष्टादशः। संवत्सरोऽष्टादशः, संवत्सरोऽष्टादशः। यदष्टादशिन आलभ्यन्ते। यदष्टादशिन आलभ्यन्ते, यदष्टादशिन आलभ्यन्ते। संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे। संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे, संवत्सरमेव तैराप्त्वा यजमानो वरुन्धे। अग्निष्ठे एन्यान् पशूनुपाकरोति। अग्निष्ठे एन्यान् पशूनुपाकरोति, अग्निष्ठे एन्यान् पशूनुपाकरोति। इतरेषु यूपेष्वष्टादशिनो जामित्वाय। इतरेषु यूपेष्वष्टादशिनो जामित्वाय, इतरेषु यूपेष्वष्टादशिनो जामित्वाय। नव नवा लभ्यन्ते सवीर्यत्वाय। नव नवा लभ्यन्ते सवीर्यत्वाय, नव नवा लभ्यन्ते सवीर्यत्वाय। यदारण्यैः सर्गस्थापयेत्। यदारण्यैः सर्गस्थापयेत्, यदारण्यैः सर्गस्थापयेत्। व्यवस्येतां पिता पुत्रौ। व्यवस्येतां पिता पुत्रौ, व्यवस्येतां पिता पुत्रौ। व्यध्वानः क्रामेयुः। व्यध्वानः क्रामेयुः, व्यध्वानः क्रामेयुः। विदूरं ग्रामयोर्ग्रामान्तौ स्याताम्। दूरं ग्रामयोर्ग्रामान्तौ स्यातां, दूरं ग्रामयोर्ग्रामान्तौ स्याताम्। ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायेरन्। ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायेरन्। ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वाजायेरन्। तदाहुः। तदाहुः, तदाहुः। अपशवो वा एते। अपशवो वा एते, अपशवो वा एते। यदारण्याः। यदारण्याः, यदारण्याः। यदारण्यैः सर्गस्थापयेत्। यदारण्यैः सर्गस्थापयेत्, यदारण्यैः सर्गस्थापयेत्। क्षिप्रे यजमानमरण्यं मृतकं हरेयुः। क्षिप्रे यजमानमरण्यं मृतकं हरेयुः, क्षिप्रे यजमानमरण्यं मृतकं हरेयुः। अरण्यायतना ह्यारण्याः पशव इति। अरण्यायतना ह्यारण्याः पशव इति, अरण्यायतना ह्यारण्याः पशव इति। यत्पशून्न लभेत। यत्पशून्न लभेत, यत्पशून्न लभेत। अनवरुद्धा अस्य पशवः स्युः। अनवरुद्धा अस्य पशवः स्युः, अनवरुद्धा अस्य पशवः स्युः। यत्पर्यग्निकृतानुत्सृजेत्। यत्पर्यग्निकृतानुत्सृजेत्, यत्पर्यग्निकृतानुत्सृजेत्। यज्ञवेषसं कुर्यात्। यज्ञवेषसं कुर्यात्, यज्ञवेषसं कुर्यात्। यत्पशो नालभते। यत्पशो नालभते, यत्पशो नालभते। तेनैव पशो न वरुन्धे। तेनैव पशो न वरुन्धे, तेनैव पशो न वरुन्धे। यत्पर्यग्निकृतानुत्सृजत्ययज्ञवेषसाय। यत्पर्यग्निकृतानुत्सृजत्ययज्ञवेषसाय, यत्पर्यग्निकृतानुत्सृजत्ययज्ञवेषसाय। अवरुद्धा अस्य पशवो भवन्ति। अवरुद्धा अस्य पशवो भवन्ति, अवरुद्धा अस्य पशवो भवन्ति। न यज्ञवेषसं भवति। न यज्ञवेषसं भवति, न यज्ञवेषसं भवति। न यजमानमरण्यं मृतकं हरन्ति। न यजमानमरण्यं मृतकं हरन्ति। ग्राम्यैः सर्गस्थापयति। ग्राम्यैः सर्गस्थापयति। ग्राम्यैः सर्गस्थापयति। एते वै पशवः क्षेमो नाम। एते वै पशवः क्षेमो नाम। एते वै पशवः क्षेमो नाम। The vaha is down. So एते वै पशवः क्षेमो नाम। एते वै पशवः क्षेमो नाम। एते वै पशवः क्षेमो नाम। Yes. संपिता पुत्राववस्यतः। संपिता पुत्राववस्यतः। संपिता पुत्राववस्यतः। समध्वानः क्रामन्ति। समध्वानः क्रामन्ति। समध्वानः क्रामन्ति। समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः। समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः। समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः। नर्क्षीकाः पुरुषव्याघ्राः परिमोषिण आव्याधिनीस्तस्करा अरण्येष्वजायन्ते। नर्क्षीकाः पुरुषव्याघ्राः परिमोषिणाः व्याधिनीस्तस्करा अरण्येष्वाजायन्ते। नर्क्षीकाः पुरुषव्याघ्राः परिमोषिणाः व्याधिनीस्तस्करा अरण्येष्वाजायन्ते। ऋतवस्यातामुत्सृजेत्स्यतस्त्रीणि च। ऋतवस्यातामुत्सृजेत्स्यतस्त्रीणि च। ऋतवस्यातामुत्सृजेत्स्यतस्त्रीणि च। प्रजापतिरकामयतो भौ लोकाववरुन्धीयेति। प्रजापतिरकामयतो भौ लोकाववरुन्धीयेति। प्रजापतिरकामयतो भौ लोकाववरुन्धीयेति। स एतानुभयान् पशूनपश्यत्। स एतानुभयान् पशूनपश्यत्। स एतानुभयान् पशूनपश्यत्। ग्राम्यागश्चारण्यागश्च। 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 तानालभत। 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 तैर्वैसौ भौ लोकावबारुन्धा। तैर्वैसौ भौ लोकावबारुन्धा। तैर्वैसौ भौ लोकावबारुन्धा। ग्राम्यैरेव पशुभिरिमं लोकमवारुन्धा। ग्राम्यैरेव पशुभिरिमं लोकमवारुन्धा। ग्राम्यैरेव पशुभिरिमं लोकमवारुन्धा। आरण्यैरमम्। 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 यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। यदारण्यान्। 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 अमन्तैः। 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 अनवरुद्धो वा एतस्य संवत्सर इत्याहुः। अनवरुद्धो वा एतस्य संवत्सर इत्याहुः। अनवरुद्धो वा एतस्य संवत्सर इत्याहुः। य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति। य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति। य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति। एतावान् वै संवत्सरः। एतावान् वै संवत्सरः। एतावान् वै संवत्सरः। यच्चातुर्मास्यानि। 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 यदेते चातुर्मास्याः पशव आलभ्यन्ते। यदेते चातुर्मास्याः पशव आलभ्यन्ते। यदेते चातुर्मास्याः पशव आलभ्यन्ते। प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे। प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे। प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे। विवा एष प्रजया पशुभिर्वृध्यते। विवा एष प्रजया पशुभिर्वृध्यते। विवा एष प्रजया पशुभिर्वृध्यते। यः संवत्सरं प्रयुङ्क्ते। यः संवत्सरं प्रयुङ्क्ते। यः संवत्सरं प्रयुङ्क्ते। संवत्सरः सुवर्गो लोकः। संवत्सरः सुवर्गो लोकः। संवत्सरः सुवर्गो लोकः। सुवर्गं तु लोकन्नापराध्नोति। स्वर्गं तु लोकन्नापराध्नोति। स्वर्गं तु लोकन्नापराध्नोति। प्रजा वै पशव एकादशिनी। प्रजा वै पशव एकादशिनी। प्रजा वै पशव एकादशिनी। यदेत ऐकादशिनाः पशव आलभ्यन्ते। यदेत ऐकादशिनाः पशव आलभ्यन्ते। यदेत ऐकादशिनाः पशव आलभ्यन्ते। साक्षादेव प्रजां पशून् यजमानो वरुन्धे। साक्षादेव प्रजां पशून् यजमानो वरुन्धे। साक्षादेव प्रजां पशून् यजमानो वरुन्धे। प्रजापतिर्विराजमसृजत। सा सृष्टाश्वमेधं प्राविशत्। सा सृष्टाश्वमेधं प्राविशत्। सा सृष्टाश्वमेधं प्राविशत्। तान् दशिभिरनुप्रायुङ्क्ता। तान् दशिभिरनुप्रायुङ्क्ता। तान् दशिभिरनुप्रायुङ्क्ता। तामाप्नोत्। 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 तामाप्त्वा दशिभिरवारुन्धा। तामाप्त्वा दशिभिरवारुन्धा। तामाप्त्वा दशिभिरवारुन्धा। यद्दशिना लभ्यन्ते। यद्दशिना लभ्यन्ते। यद्दशिना लभ्यन्ते। विराजमेव तैराप्त्वा यजमानो वरुन्धे। विराजमेव तैराप्त्वा यजमानो वरुन्धे। विराजमेव तैराप्त्वा यजमानो वरुन्धे। एकादशदशत आलभ्यन्ते। एकादशदशता लभ्यन्ते। एकादशदशता लभ्यन्ते। एकादशाक्षरा दृष्टुप्। एकादशाक्षरा दृष्टुप्। एकादशाक्षरा दृष्टुप्। त्रैष्टुभाः पशवः। त्रैष्टुभाः पशवः। त्रैष्टुभाः पशवः। पशूनेवावरुन्धे। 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 वैश्वदेवो वा अश्वः। वैश्वदेवो वा अश्वः। वैश्वदेवो वा अश्वः। नानादेवत्या आः पशवो भवन्ति। नानादेवत्या आः पशवो भवन्ति। नानादेवत्या आः पशवो भवन्ति। अश्वस्य सर्वत्वाय। अश्वस्य सर्वत्वाय। अश्वस्य सर्वत्वाय। नानारूपा भवन्ति। नानारूपा भवन्ति। नानारूपा भवन्ति। तस्मान्नानारूपाः पशवः। तस्मान्नानारूपाः पशवः। तस्मान्नानारूपाः पशवः। बहुरूपा भवन्ति। बहुरूपा भवन्ति। बहुरूपा भवन्ति। तस्माद् बहुरूपाः पशवः समृद्ध्यै। तस्मात् बहुरूपाः पशवः समृद्ध्यै। तस्मात् बहुरूपाः पशवः समृद्ध्यै। आरण्यान् लोको दशिन आलभ्यन्ते नानारूपाः पशवो द्वे च। आरण्यान् लोको दशिना लभ्यन्ते नानारूपाः पशवो द्वे च। आरण्यान् लोको दशिना लभ्यन्ते नानारूपाः पशवो द्वे च। अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते। अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते। अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते। अमुष्मा आरण्याः। मुष्मा आरण्याः। मुष्मा आरण्याः। यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। यद्ग्राम्यान् पशूनालभते। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। इममेव तैर्लोकमवरुन्धे। यदारण्यान्। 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 अमुन्तैः। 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 उभयान् पशूनालभते। उभयान् पशूनालभते। उभयान् पशूनालभते। ग्राम्यागश्चारण्यागश्च। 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 उभयोर्लोकयोरवरुद्ध्यै। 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 उभयान् पशूनालभते। उभयान् पशूनालभते। उभयान् पशूनालभते। ग्राम्यागश्चारण्यागश्च। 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 उभयेषां पशूनामवरुद्ध्यै। उभयेषां पशूनामवरुद्ध्यै। उभयेषां पशूनामवरुद्ध्यै। त्रयस्त्रयो भवन्ति। त्रयस्त्रयो भवन्ति। त्रयस्त्रयो भवन्ति। त्रय इमे लोकाः। त्रय इमे लोकाः। त्रय इमे लोकाः। येषां लोकानामाप्त्यै। येषां लोकानामाप्त्यै। येषां लोकानामाप्त्यै। ब्रह्मवादिनो वदन्ति। ब्रह्मवादिनो वदन्ति। ब्रह्मवादिनो वदन्ति। कस्मात् सत्यात्। कस्मात् सत्यात्। कस्मात् सत्यात्। अस्मिन् लोके बहवः कामा इति। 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 यत्समानेभ्यो देवताभ्योऽन्ये पशवः लभ्यन्ते। यत्समानेभ्यो देवताभ्योऽन्ये पशवः लभ्यन्ते। यत्समानेभ्यो देवताभ्योऽन्ये पशवः लभ्यन्ते। अस्मिन्नेव तल्लोके कामान् दधाति। अस्मिन्नेव तल्लोके कामान् दधाति। अस्मिन्नेव तल्लोके कामान् दधाति। तस्मादस्मिन् लोके बहवः कामाः। तस्मादस्मिन् लोके बहवः कामाः। तस्मादस्मिन् लोके बहवः कामाः। त्रयाणां त्रयाणागं सह वपा जुहोति। त्रयाणां त्रयाणागुं सह वपा जुहोति। त्रयाणां त्रयाणागुं सह वपा जुहोति। त्र्यावृतो वै देवाः। त्र्यावृतो वै देवाः। त्र्यावृतो वै देवाः। त्र्यावृतैमे लोकाः। त्र्यावृतैमे लोकाः। त्र्यावृतैमे लोकाः। एषां लोकानामाप्त्यै। एषां लोकानामाप्त्यै। एषां लोकानामाप्त्यै। एषां लोकानां क्लृप्त्यै। एषां लोकानां क्लृप्त्यै। एषां लोकानां क्लृप्त्यै। पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगुंसायै। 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 युञ्जन्ति ब्रध्नमित्याह। युञ्जन्ति ब्रध्नमित्याह। युञ्जन्ति ब्रध्नमित्याह। असौ वा आदित्यो ब्रध्नः। असौ वा आदित्यो ब्रध्नः। असौ वा आदित्यो ब्रध्नः। आदित्यमेवास्मै युनक्ति। आदित्यमेवास्मै युनक्ति। आदित्यमेवास्मै युनक्ति। अरुषमित्याह। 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 अग्निर्वा अरुषः। अग्निर्वा अरुषः। अग्निर्वा अरुषः। अग्निमेवास्मै युनक्ति। अग्निमेवास्मै युनक्ति। अग्निमेवास्मै युनक्ति। चरन्तमित्याह। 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 वायुर्वै चरन्। वायुर्वै चरन्। वायुर्वै चरन्। वायुमेवास्मै युनक्ति। वायुमेवास्मै युनक्ति। वायुमेवास्मै युनक्ति। परितस्थुष इत्याह। परितस्थुष इत्याह। परितस्थुष इत्याह। इमे वै लोकाः परितस्थुषः। इमे वै लोकाः परितस्थुषः। इमे वै लोकाः परितस्थुषः। इमानेवास्मै लोकान् युनक्ति। इमानेवास्मै लोकान् युनक्ति। इमानेवास्मै लोकान् युनक्ति। रोचन्ते रोचनादिवीत्याह। रोचन्ते रोचनादिवीत्याह। रोचन्ते रोचनादिवीत्याह। नक्षत्राणि वै रोचनादिवी। नक्षत्राणि वै रोचनादिवी। नक्षत्राणि वै रोचनादिवी। नक्षत्राण्येवास्मै रोचयति। नक्षत्राण्येवास्मै रोचयति। नक्षत्राण्येवास्मै रोचयति। युञ्जन्त्यस्य काम्येत्याह। युञ्जन्त्यस्य काम्येत्याह। युञ्जन्त्यस्य काम्येत्याह। कामानेवास्मै युनक्ति। कामानेवास्मै युनक्ति। कामानेवास्मै युनक्ति। हरिविपक्षसेत्याह। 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 इमे वै हरिविपक्षसा। इमे वै हरिविपक्षसा। इमे वै हरिविपक्षसा। इमे एवास्मै युनक्ति। इमे एवास्मै युनक्ति। इमे एवास्मै युनक्ति। शोणाधृष्णो नृवाहसेत्याह। शोणाधृष्णो नृवाहसेत्याह। शोणाधृष्णो नृवाहसेत्याह। अहोरात्रे वै नृवाहसा। अहोरात्रे वै नृवाहसा। अहोरात्रे वै नृवाहसा। अहोरात्रे एवास्मै युनक्ति। अहोरात्रे एवास्मै युनक्ति। अहोरात्रे एवास्मै युनक्ति। एता एवास्मै देवता युनक्ति। एता एवास्मै देवता युनक्ति। एता एवास्मै देवता युनक्ति। स्वर्गस्य लोकस्य समष्ट्यै। स्वर्गस्य लोकस्य समष्ट्यै। स्वर्गस्य लोकस्य समष्ट्यै। केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति। केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति। केतुं कृण्वन्न केतव इति ध्वजं प्रतिमुञ्चति। यश एवैनकं राज्ञा अङ्गमयति। यश एवैनकं राज्ञा अङ्गमयति। यश एवैनकं राज्ञा अङ्गमयति। जीमूतस्यैव भवति प्रतीकमित्याह। जीमूतस्यैव भवति प्रतीकमित्याह। जीमूतस्यैव भवति प्रतीकमित्याह। यथा यजुरेवैतत्। एते पन्थानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै। एते पन्थानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै। एते पन्थानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानं वाचयत्यभिजित्यै। परा वा एतस्य यज्ञ एति। परा वा एतस्य यज्ञ एति। परा वा एतस्य यज्ञ एति। यस्य पशुरुपाकृतोऽन्यत्र वेद्या एति। यस्य पशुरुपाकृतोऽन्यत्र वेद्या एति। यस्य पशुरुपाकृतोऽन्यत्र वेद्या एति। एतग्स्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह। एतग्स्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह। एतग्स्तोतरेतेन पथा पुनरश्वमावर्तयासि न इत्याह। वायुर्वै स्तोता। वायुर्वै स्तोता। वायुर्वै स्तोता। वायुमेवास्य परस्ताद्दधात्यावृत्यै। वायुमेव परस्ताद्दधात्यावृत्यै। वायुमेवास्य परस्ताद्दधात्यावृत्यै। यथा वै हविषो गृहीतस्य स्कन्दति। यथा वै हविषो गृहीतस्य स्कन्दति। यथा वै हविषो गृहीतस्य स्कन्दति। एवं वा एतदश्वस्य स्कन्दति। एवं वा एतदश्वस्य स्कन्दति। एवं वा एतदश्वस्य स्कन्दति। यदस्योपाकृतस्य लोमानि क्षीयन्ते। यदस्योपाकृतस्य लोमानि क्षीयन्ते। यदस्योपाकृतस्य लोमानि क्षीयन्ते। यद्वालेषु काचा नावयन्ति। यद्वालेषु काचा नावयन्ति। यद्वालेषु काचा नावयन्ति। लोमान्येवास्य तत्संभरन्ति। लोमान्येवास्य तत्संभरन्ति। लोमान्येवास्य तत्संभरन्ति। भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति। भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति। भूर्भुवः सुवरिति प्राजापत्याभिरावयन्ति। प्राजापत्यो वा अश्वः। प्राजापत्यो वा अश्वः। प्राजापत्यो वा अश्वः। त्वयैवैनं देवतया समर्थयन्ति। उभयैवैनं देवतया समर्थयन्ति। उभयैवैनं देवतया समर्थयन्ति। स्वरैवैनं देवतया समर्थयन्ति। वरैवैनं देवतया समर्थयन्ति। वरैवैनं देवतया समर्थयन्ति। स्वरैवैनं देवतया समर्थयन्ति। परैवैनं देवतया समर्थयन्ति। परैवैनं देवतया समर्थयन्ति। We are in 16, number 3 padam. स्वयैवैनं देवतया समर्थयन्ति। स्वयैवैनं देवतया समर्थयन्ति। स्वयैवैनं देवतया समर्थयन्ति। भूरिति महिषी। भूरिति महिषी। भूरिति महिषी। भुव इति वावाता। भुव इति वावाता। भुव इति वावाता। सुवरिति परिवृत्ति। सुवरिति परिवृत्ति। सुवरिति परिवृत्ति। एषां लोकानामभिजित्यै। एषां लोकानामभिजित्यै। एषां लोकानामभिजित्यै। हिरण्यया आः काचा भवन्ति। हिरण्यया आः काचा भवन्ति। हिरण्यया आः काचा भवन्ति। ज्योतिर्वै हिरण्यम्। ज्योतिर्वै हिरण्यम्। ज्योतिर्वै हिरण्यम्। राष्ट्रमश्वमेधः। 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 ज्योतिश्चैवास्मै राष्ट्रं च समीची दधाति। ज्योतिश्चैवास्मै राष्ट्रं च समीची दधाति। ज्योतिश्चैवास्मै राष्ट्रं च समीची दधाति। सहस्रं भवन्ति। सहस्रं भवन्ति। सहस्रं भवन्ति। स्वर्गस्य लोकस्य अभिजित्यै। सहस्रसंमितः सुवर्गो लोकः। सहस्रसंमितः सुवर्गो लोकः। सहस्रसंमितः सुवर्गो लोकः। स्वर्गस्य लोकस्य अभिजित्यै। स्वर्गस्य लोकस्य अभिजित्यै। स्वर्गस्य लोकस्य अभिजित्यै। अपवा एतस्मात् तेज इन्द्रियं वशवः श्रीः क्रामन्ति। अपवा एतस्मात् तेज इन्द्रियं वशवः श्रीः क्रामन्ति। अपवा एतस्मात् तेज इन्द्रियं वशवः श्रीः क्रामन्ति। यो अश्वमेधेन यजते। यो अश्वमेधेन यजते। यो अश्वमेधेन यजते। वसवस्त्वान् जन्तुगायत्रेण छन्दसेति महिष्यभ्यनक्ति। तेजो वा आज्यं तेजो गायत्री तेजसैवास्मै तेजो वरुन्धे। रुद्रास्त्वा अञ्जन्तु त्रैष्टुभेन छन्दसेति वा वाता। तेजो वा आज्यं इन्द्रियं त्रिष्टुप् तेजसैवास्मा इन्द्रियमवरुन्धे। आदित्यास्त्वा अञ्जन्तु जागतेन छन्दसेति परिवृत्ति। तेजो वा आज्यं पशवो जगति तेजसैवास्मै पशूनवरुन्धे। पत्नयोऽभ्यञ्जन्ति श्रिया वा एतद्रूपम् यत्पत्नयः श्रियमेवास्मिन् तद्दधति। नास्मात् तेज इन्द्रियं पशवः श्रीरपक्रामन्ति। ताजीन् छाचीन् यशो मम इत्यतिरिक्तमन्नमश्वायोपाहरन्ति। प्रजामेवान्नादीं कुर्वते एतद्देवा अन्नमत्तैतदन्नमध्ये प्रजापत इत्याह। प्रजायामेवान्नाद्यं दधते यदि नावजिघ्रेत् अग्निः पशुरासीदित्यवघ्रापयेत्। अवहैव जिघ्रति आक्रान् वाजीक्रमैद्यत्यक्रमीद्वाजीद्यौस्ते पृष्ठं पृथिवी सधस्थमित्यश्वमनुमन्त्रयते। आक्रान् वाजीक्रमैरत्यक्रमीद्वाजीद्यौस्ते पृष्ठं पृथिवी सधस्थमित्यश्वमनुमन्त्रयते। आक्रान् वाजीक्रमैरत्यक्रमीद्वाजीद्यौस्ते पृष्ठं पृथिवी सधस्थमित्यश्वमनुमन्त्रयते। एषां लोकानामभिजित्यै समिद्धो अञ्जन् कृतरं मतीनामित्यश्वस्याप्रियो भवन्ति स्वरूपत्वाय। समिद्धो अञ्जन् कृतरं मतीनामित्यश्वस्याप्रियो भवन्ति स्वरूपत्वाय। परितस्थुष इत्याहेमे एवास्मै युनक्त्यभिजित्यै भरन्त्यश्वमेधे रुन्धे रूपं जिघ्रति त्रीणि च। तेजसा वा एष ब्रह्मवर्चसेन व्यध्यते। यो अश्वमेधेन यजते। होता च ब्रह्मा च ब्रह्मोद्यं वदतः। तेजसा चैवैनं ब्रह्मवर्चसेन च समर्धयतः। दक्षिणतो ब्रह्मा भवति। दक्षिणत आयतनो वै ब्रह्मा। बार्हस्पत्यो वै ब्रह्मा। ब्रह्मवर्चसमेवास्य दक्षिणतो दधाति। तस्मात् दक्षिणोर्धो ब्रह्मवर्चसितरः। उत्तरो होता भवति। उत्तरतो होता भवति। उत्तरत आयतनो वै होता। हरिः ओम्।